हरि ओम्। ओं श्री पद्मावती देव्यै नमः। रथसप्तमी महोत्सवे द्वितीयं वाहनं हंसवाहनं भवति। हंसः नीर-क्षीर-विवेकस्य प्रतीकं। यथा हंसः जलात् क्षीरं पृथक् करोति, तदेव श्रीपद्मावती अम्मवारु अस्मिन् वाहने स्थित्वा भक्तानां बुद्धौ विवेकमार्गं दर्शयति। इयं सेवा जीवस्य अज्ञाननिवारणाय तथा सत् असत् ज्ञानप्राप्तये अतीव मुख्या अस्ति। हंसवाहने श्रीपद्मावती देवी साक्षात् ज्ञानसरस्वतीस्वरूपेण विराजते। सा अत्र धवल-श्वेतवर्णस्य दिव्यवस्त्रैः सुशोभिता भवति। तस्याः हस्ते वीणा, पुस्तकम्, अक्षमाला च शोभन्ते। तस्याः मुखमण्डले विद्यमाना शान्तिः तथा ब्रह्मतेजः भक्तानां मनसि निर्मलतां जनयति। इयं मनमोहकमूर्तिः साक्षात् विद्याः अधिष्ठतरी इव भासते। अस्मिन् वाहने रजतवर्णस्य हंसः अतीव सुन्दरः दृश्यते। हंसस्य द्वलवर्णः शुद्धसात्विकगुणस्य निदर्शनं। मन्दगत्या वितिषु संचरन् हंसः भक्तानां तापं हरति। यदा भक्तः हंसवाहनस्थां देवीं पश्यति, तदा तस्य चित्तं गङ्गाजलमिव निर्मलं भवति। देवी अत्र शान्तिप्रिया सती सर्वलोकाय ज्ञानप्रकाशं वितरति। आगमशास्त्रेषु हंसवाहनं परमहंसस्थिते प्रतीकं मन्यते। यथा हंसः मानसोत्तरे रमते, तथा भक्तानां मनः भगवत्याः चरणपद्मेषु रमेत् इति अस्याः सेवायाः भावः। शास्त्रेषु वर्णितं यत् शारदा शारदाम्बोजवदना वदनाम्बुजे, तद्देव अत्र पद्मावती देवी वाग्देवी भूत्वा भक्तानां जिह्वाग्रे वसति। इयं सेवा मेघाशक्तं तथा वाक्शुद्धिं प्रदातुं समर्था अस्ति। ओं श्री पद्मावती देव्यै नमः।